हरि ओं प्रियच्छात्राः, संस्कृतसंवेदनमालिकायाः भवतां हार्दं स्वागतं। दूरदर्शनद्वारा विद्यागमः इति मालिकायां वयं स्मः। अतः इदानीं प्रार्थनया कक्षायाः आरम्भं कुर्मः। सर्वे नमनं कृत्वा तिष्ठन्तु। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। इदानीं दीपावलीपर्वकालः सम्पन्नः। भवन्तः हर्षेण आचरितवन्तः इत्यपि अहं भावयामि। भवन्तः किं किं कृतवन्तः इति एकवारं प्रश्नोत्तररूपेण कुर्मः। किं किं कृतवन्तः? भवान् किं कृतवान्? दीपावलीपर्वकाले किं कृतवान् भवान्? ओ, तत्र भोजने रुचिः अस्ति, अतः भोजनविषये उक्तवान्, समीचीनम्। एवमेव अन्यः किं कृतवान्? श्वेता भवती किं कृतवती? आम्, तत्र नूतनवस्त्रं धृतवती भवति। आम्, समीचीनम्। एवमेव किं कृतवन्तः? पूजादिकं न कृतवन्तः वा? कृतवन्तः। आम्, एवमेव गृहं सर्वं किं कृतवन्तः? अलङ्कारं कृतवन्तः। समीचीनं, शोभनम्। एवमेव अन्यः किं कृतवान्? भूषणः, भवान् किं कृतवान् गृहे? आम्, मातापितरौ नमस्कृतवान् वा? शोभनं, शोभनम्। आम्, तर्हि पर्वकाले वयं किं कुर्मः इत्युक्ते अलङ्कारादिकं कुर्मः। गृहम् एवमेव वयमपि अलङ्कृताः भवामः। तर्हि अद्यतनविषयः कः इति भवन्तः ज्ञातवन्तः इति भावयामि। तत्र पश्यन्तु चित्राणि। तत्र देवः, अलङ्कृतः देवः वर्तते। तत्र अलङ्कृतः देवः वर्तते। एवमेव तत्र अलङ्कारवस्तूनि अपि सन्ति। अत्र एतद् बालिकाः सम्यक् जानन्ति किमिति। हां, तत्र अलङ्कारिकवस्तूनि अत्र सन्ति। तर्हि इदानीम् अद्यतनविषयः अस्ति भवतां नवमकक्षायां विद्यमानः 19. पाठः अलङ्कारः इति। इदानीं तत्र प्रवेशं कुर्मः वयम्। आम्, 19. पाठः अलङ्कारः इति। तर्हि अलङ्कारः इत्युक्ते किम्? अलङ्कारः इत्युक्ते किम्? आम्, भुवनः वदति वा? अलङ्कारः इत्युक्ते किम्? एतावत्पर्यन्तं वयं चर्चां कृतवन्तः खलु। अलङ्कारः इत्युक्ते किम्? आम्, वस्तूनि उपयोगं कृत्वा किमपि इदानीं वदामः खलु, पौडर् चूर्णादिकम् उपयोगं कृत्वा वयमपि अलङ्कारं कुर्मः, तदिति अलङ्कारं। समीचीनम्। एवमेव हाम्, अन्यः अपि उक्तवान्, तत्र वस्तूनि मालादिकम् उपयोगं कृत्वा वयं यत्र अलङ्कारं कुर्मः तदपि अलङ्कारः इति वदामः। एतद् बाह्यम् अभवत्। तर्हि काव्येषु किम् इति पश्यामः। यतः पाठः अस्ति काव्याधारितं वर्तते इदानीम्। अतः मम्मटः इति कश्चन कविः, सः किं वदति? काव्यं नाम सः वदति शब्दार्थौ सहितौ काव्यम् इति कथयति सः। शब्दः अर्थः सहितौ इति योजयित्वा सः काव्यम् इति कथयति। काव्यं नाम कवेः कर्म काव्यम् इति भवति। कवेः कर्म, कविः किं करोति इत्युक्ते वर्णयति, विशेषतया दर्शयति। एकं वस्तु अस्ति चेत् वयम् एवं पश्यामः, किन्तु कविः तथा न प्रकटयति। सः कथं वदति इत्युक्ते तत्र रसः, तत्र आकर्षणं भवेत्, तथा सः अस्माकं कृते बोधयति। अतः सः कविः इति भवति। अतः मम्मटः कथयति कवेः कर्म काव्यं। काव्यस्य लक्षणं किम् इत्युक्ते सः कथयति शब्दश्च अर्थश्च शब्दार्थौ इति भवति। शब्दार्थौ सहितौ, सहितौ एव तत्र काव्यम् इति भवति। अग्रे गच्छामः। तत्र यथा अस्माकं शरीरे अन्तः विद्यते खलु, आत्मा जीवः अस्ति, तथैव काव्यस्यापि आत्मा भवति रसः। तर्हि नवरसाः एव काव्यस्य आत्मा भवति, जीवः भवति। तत् जीवः एव प्रधानं भवति। शरीरम् अस्ति चेत् यदि रसः नास्ति काव्यमपि तत्र निष्प्रयोजकं भवति। तदर्थम् अत्र किमस्ति? शृङ्गारादिरसाः एव तत्र आत्मा भवति इति। अग्रे गच्छामः।
अग्रिमम् अस्ति तत्र शरीरं किं देहं किमस्ति तर्हि इत्युक्ते काव्यस्य शरीरम् इत्युक्ते तत्र शब्द अर्थः इति। अतः शब्दार्थौ एव काव्यस्य शरीरं भवति इति सः तत्र काव्ये वदन्ति। तत्र पुनः भवन्तः पश्यन्तु, शब्दार्थयोः सौन्दर्यं वर्धयितुम् अलङ्कारस्य प्रयोगं करोति कविः। कविः किं करोति? अलङ्कारस्य ईषद् वर्धनं कर्तव्यम्। एवमेव पठामश्चेत् किमपि रसः नास्ति चेत् न, तत्र रसः एव नास्ति चेत् किमपि न खादामः। षड्रसः नास्ति चेत् वयं किं कुर्मः? एतन् मास्तु मह्यं, यतः रुचिः नास्ति इति वदामः। एवमेव काव्यस्यापि रसोत्पादनाय कविः किं करिष्यति इत्युक्ते सः अलङ्कारान् उपयुज्य सः काव्यस्य वर्धनं नाम काव्यस्य शोभावर्धनं सः करिष्यति। अतः अलङ्काराः काव्यानां शोभावर्धकाः भवन्ति। यथा वयं वस्तूनि उपयुज्य यथा वयम् अलङ्कारान् कृत्वा इदानीं शोभायमानाः इव भवामः, तथैव काव्यस्य शोभावर्धकाः भवन्ति इमे अलङ्काराः। तत्र अलङ्काराः द्विधा विभक्तौ। तत्र शब्दालङ्कारः, अर्थालङ्कारश्च। शब्दालङ्कारः नाम काव्यसौन्दर्यवर्धकः शब्दविन्यासक्रमः शब्दालङ्कारः। नाम शब्दान् उपयुज्य काव्यस्य सौन्दर्यं यदि वर्धयामः तत्र शब्दालङ्कारः इति वदामः। अर्थालङ्कारः इत्यस्य अर्थः यत्र अर्थस्यैव प्राधान्यं भवति, अपि च अर्थेन एव काव्यस्य सौन्दर्यं वर्धते, तदा तत्र अर्थालङ्कारः इति तत्र वदामः। अग्रे गच्छामः। ईषद् तत्र शब्दालङ्कारः कः नाम शब्दालङ्कारं कथं प्रयोगं कुर्मः इति इदानीं पश्यामः। तत्र प्रथमम् अस्ति अनुप्रासालङ्कारः इति। अनुप्रासः किं नाम? अनुप्रासः इति चेत् लक्षणम् अस्ति एकस्यैव व्यञ्जनस्य अनेक आवृत्तिः अनुप्रासः इति। एकस्यैव व्यञ्जनस्य, तर्हि व्यञ्जनं नाम किं? भवन्तः पूर्वमेव अधीतवन्तः, पुनः स्मरणार्थम् अहं कथयामि। तत्र अक्षराणि भवन्ति, तत्र स्वराः, व्यञ्जनानि, एवमेव तत्र अन्तिमम् अयोगवाहः इति अस्ति। तत्र व्यञ्जनानि इत्युक्ते क आरभ्य ह पर्यन्तं, नाम अवर्गीयवर्गीयव्यञ्जनानि उपयुज्य वयं किं वदामः? तत्र व्यञ्जनाक्षरं वा इति वदामः। तत्र व्यञ्जनाक्षरस्य एकस्यैव व्यञ्जनाक्षरस्य अनेक आवृत्तिः पुनः पुनः यदि आगच्छति, वारं वारं यदि एकः एव वर्णः आयाति, तदा वयं किं वदामः? तस्य अनुप्रासालङ्कारः इति संज्ञां यच्छामः। तर्हि एकवारम् उदाहरणतया पश्यामः चेत् अत्र अस्ति ऐगिरि नन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते। भवन्तः जानन्ति एतद् महिषासुरमर्दिनी नाम स्तोत्रं वर्तते। अत्र ऐगिरिनन्दिनी इत्यस्यां पङ्क्तौ किमस्ति इत्युक्ते तत्र न नकारस्य, अत्र दकारस्य नकारस्य च अनेक आवृत्तिः। भवन्तः पश्यन्तु, प्रथमापङ्क्तौ तत्र विद्यते नकारः, एवमेव दकारस्य पुनः पुनः तत्र वारं वारं अथवा व्यञ्जनाक्षरम् आगच्छत् अस्ति। पश्यामश्चेत् पश्यतु, तत्र नकारः नि, पुनः न नि इति तत्र पुनः पुनः आवर्तनम् अस्ति। अतः अत्र किं वदामः? तत्र अनुप्रासालङ्कारः इति अस्य नाम अस्ति। अतः अत्र दकारस्य नकारस्य च अनेक आवृत्तिः नाम वारं वारं यदि आगच्छति, पुनः पुनः यदि आगच्छति, भृशं यदि आगच्छति, तस्य आवृत्तिः इति वदामः। अनेक आवृत्तिः वारं वारं यदि आगच्छति तदा आवृत्तिः इति तस्य नाम। अतः अत्र अनुप्रासालङ्कारः इति अत्र निर्देशितं वर्तते। अग्रे गच्छामः। इदानीं द्वितीयालङ्कारः अस्ति शब्दालङ्कारे। इदानीं द्वितीयम् उदाहरणं पश्यामः। दूरीकरोतु दुरितं गौरीचरणपङ्कजम् इत्यस्ति। अत्र दूरीकरोतु दुरितम्, अत्र पश्यन्तु, दूरि रि इत्यस्य रकारस्य तत्र पुनः पुनः अत्र आवृत्तिः अस्ति। भवन्तः ज्ञातवन्तः
अतः अत्र र इत्यक्षरस्य अनेकावृत्तिः पुनः पुनः वारं वारं तदेव अक्षरम् आगच्छत् अस्ति इति। इदानीं द्वितीयं पश्यामः। शब्दालङ्कारे द्वितीयः अस्ति तत्र यमकः इति, यमकालङ्कारः। तत्र लक्षणम् एवमस्ति, एकस्यैव शब्दस्य अनेक आवृत्तिः यमकः। एकस्यैव शब्दस्य एकमेव पदं भवति, पदस्य अनेक आवृत्तिः वारं वारं यदि आगच्छति तत्र यमकालङ्कारम् इति वदामः। तत्र उदाहरणमपि पश्यामः चेत् भवन्तः अवगच्छन्ति। उदाहरणं पश्यामः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। अत्र किम् आगतम् अस्ति? शब्दं पश्यन्तु भवन्तः। शब्दं कः शब्दः अनेकावृत्तिः इव दृश्यते इति पश्यन्तु भवन्तः। महती पश्यतु, कः शब्दः पुनः पुनः आगच्छन्नस्ति इति पश्यतु। कः शब्दः? शारदा इति शब्दः पुनः पुनः आगच्छन्नस्ति। समीचीनं। शारदा, अत्र शारदा इति शब्दस्य अनन्तरं वदना इति। समीचीनं भुवनः, समीचीनं। विघ्नेशः सर्वदा इत्यपि अस्ति। समीचीनं। अनन्तरं तत्र सन्निधिः इति शब्दस्यापि अनेकावृत्तिः, नाम पुनः पुनः तस्य शब्दस्य प्रयोगः अस्माभिः दृश्यते। अतः तत्र किमस्ति? शारदा, वदना, सर्वदा, अनन्तरं सन्निधिः इति इमे शब्दाः तत्र अनेकावृत्तिः इति वदामः। अनेकावृत्तिः अभवत् तस्य। तर्हि अग्रे गच्छामः। पुनः एकवारं मननार्थं वयम् एकवारं निजहृदि विकसन्तः सन्ति सन्तः कियन्तः इति एकवारं भवन्तः मनसि ध्यानेन पश्यन्तु। किमस्ति अत्र? अनेकावृत्तिः किमस्ति इति पश्यन्तु भवन्तः। पश्यन्तु अत्र किमस्ति इति। सर्वे पश्यन्तु, छात्राः पश्यन्तु। वदतु, ईशानः वदतु। तकारस्य अनेकावृत्तिः। समीचीनम्। अनन्तरं किमस्ति? अमृता। सकारस्य। तकारस्य सकारस्यापि अत्र पुनः पुनः तत्र आवृत्तिः अस्ति। समीचीनम्। इदानीम् अग्रे चेत् अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। अत्रापि भवन्तः अवलोकयन्तु, कः शब्दः पुनः पुनः आगतः इति पश्यन्तु भवन्तः। अवलोकयन्तु। चिद्रूपः किमागतं? तत्र गजानन। गजानन इति शब्दस्य आवृत्तिः अस्ति। समीचीनम्। एवमेव अन्यत् पदं किमस्ति? पश्यन्तु। एकदन्तम् इत्यस्यापि तत्र आवृत्तिः अस्माभिः दृश्यते। अतः अत्र किमस्ति? यमकालङ्कारः। यमकस्य लक्षणं किमासीत्? एकस्यैव शब्दस्य अनेकावृत्तिः। अनुप्रासस्य किम्? एकस्यैव व्यञ्जनाक्षरस्य अनेकावृत्तिः पुनः पुनः यदि भवति तत्र अनुप्रासालङ्कारः इति। इदानीं भवन्तः ज्ञातवन्तः खलु? तर्हि अग्रे गच्छामः। अग्रिममस्ति अर्थालङ्कारः इति। अर्थालङ्काराः अर्थप्राधान्यं भवति अत्र। पश्यामः कथमस्ति इति। इदानीम् उपमालङ्कारः तत्र प्रथमः भवति। प्रथमः अलङ्कारः उपमालङ्कारः इति। तर्हि उपमालङ्कारस्य लक्षणं किम् इत्युक्ते, उपमा यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः इति तत्र लक्षणं कथयति जयदेवः। तर्हि उपमा यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः, तर्हि सः कथयति उपमा नाम यत्र उपमान उपमेययोः द्वयोः वस्तुनोः सादृश्यसौन्दर्यं, समानं सौन्दर्यं, तुलनात्मकं सौन्दर्यं यत्र वर्ण्यते तत्र उपमालङ्कारः इति वदामः। उपमालङ्कारो नाम उपमान उपमेययोः द्वयोः वस्तुनोः सादृश्यं, समानता यत्र दृश्यते, तुलनां यत्र कुर्मः तत्र किम् इत्युक्ते उपमालङ्कारः इति तस्य अलङ्कारस्य नाम। तत्र केचन अंशाः सन्ति।
तान् पश्यामः। तत्र उपमेयः, उपमानम्, उपमावाचकः, साधारणधर्मः। तर्हि चत्वारः अंशाः सन्ति तत्र। उपमेयः, उपमानम्, उपमानवाचकः इति एकम्, अनन्तरं साधारणधर्मः इति। तर्हि उपमेयः इत्युक्ते किम्, उपमानम् इत्युक्ते किम्, उपमानवाचकः इत्युक्ते किं, साधारणधर्मः कः अत्र इति मनसि जिज्ञासा तु आयाति एव, तत्र संशयः नास्ति, आगच्छति। तर्हि उदाहरणमस्ति मुखं चन्द्र इव मनोहरम् इति। मुखं चन्द्र इव मनोहरम् इत्यस्ति। अत्र पश्यन्तु, तत्र मुखं तु दृश्यते, भवन्तः सीता इत्येव तत्र भाति तथा। अतः उपमेयः इति शब्दः कुत्र अस्ति इत्युक्ते तस्य चित्रस्य अधः अस्ति उपमेयः इति। एवमेव उपमानम् इत्यस्य भवन्तः तत्र किं पश्यन्ति, पश्यन्तु अत्र किमस्ति, अहं तु स्पर्शयन्नस्मि इदानीं, तत्र किमस्ति, आं चन्द्रः एव, समीचीनं, सः चन्द्रः, अतः उपमानम् इति भवति। तर्हि साधारणधर्मः कः इत्युक्ते मनोहरता इत्यस्ति। मनोहारी, मनः यथा भवति, मनः भवन्तः जानन्ति आकर्षणं भवति, मनोहारी, मनसः किं करोति, अपहरणं करोति, आहरणं करोति, आकर्षणं करोति, अतः मनोहरता इति वदामः। मनोहारी, तत्र चन्द्रं दृष्ट्वा वयं किं कुर्मः, पुनः पुनः द्रष्टव्यम् इति यथा मनसि आगच्छति तथैव अत्रापि इल्ಲು ಹಾಗೆ ಏನು ಹೇಳ್ತಾರೆ ಅಂತ ಕೇಳಿದ್ರೆ ಮನಸ್ಸನ್ನು ಆಕರ್ಷಣೆ ಮಾಡುವಂಥದ್ದು ಅನ್ನೋ ರೀತಿಯಲ್ಲಿ ಹೇಳ್ತಿರೋದು. ಹಾಗಾಗಿ ಏನು ಹೇಳ್ತಾರೆ, ಮನೋಹರಂ ಅನ್ನೋ ರೀತಿಯಲ್ಲಿ ಬಳಸ್ತಾರೆ, ಮನೋಹರತ ಅನ್ನೋದು ಅದರಲ್ಲುಂಟು. ಹಾಗೆ ಉಪಮಾನ ವಾಚಕ ಯಾವುದು ಅಂತ ಕೇಳಿದ್ರೆ ಉಪಮಾನ ವಾಚಕೋ ನಾಮ ತತ್ರ ಇವ ಇತಿ ಶಬ್ದಃ ಉಪಮಾನ ವಾಚಕಃ ವದಾಮಃ. ತತ್ರ किमपि तत्र पदानि भवन्ति, इव, यथा, सदृशः इत्यादि पदानि तत्र किम् इत्युक्ते उपमानवाचकशब्दाः, उपमानवाचकाः भवन्ति. अतः भवन्तः इदानीं ज्ञातवन्तः, तथापि ईषद् वदामि अत्र उपमेयः। उपमेय इत्युक्ते वर्ण्यं वस्तु, ಯಾವ ವಸ್ತುವನ್ನು ನಾವು ವರ್ಣಿಸ್ತಿದ್ದೀವೋ ಅದು ಉಪಮೇಯ, ತತ್ರ ಉಪಮೇಯः इति वदामः. उपमानम् इत्यस्य तत्र समानं सादृश्यं कुत्र कुर्मः, नाम वर्णयामः, तद् उपमानं भवति. ಯಾವ ವಸ್ತುವನ್ನು ಹೋಲಿಸ್ತಿದ್ದೀವೋ ಆ ಹೋಲಿಸುವಂತಹ ವಸ್ತು ಏನಿದೆಯೋ ಅದು ಉಪಮಾನ. ಮಾನ ಅಂತೇಳಿದ್ರೆ ಮಾನದಂಡಂ ಇತಿ ವದಾಮಃ ಖಲು, ತತ್ರ ಮಾಪನಂ ಕುರ್ಮಃ ಖಲು. ಯಾವುದನ್ನು ಅಳತೆ ಇಟ್ಕೊಂಡು ನಾವು ನೋಡ್ತಾ ಇದ್ದೀವೋ ಅದನ್ನು ಉಪಮಾನಂ ಇತಿ ವದಾಮಃ. ಸಾಧಾರಣಧರ್ಮः ಇತ್ಯುಕ್ತೆ ಉಭಯೋः ಶಬ್ದಯೋः ನಾಮ ತತ್ರ ಮುಖಂ ಅನಂತರಂ ಚಂದ್ರः ಅನಯೋः ಶಬ್ದಯೋः तत्र कथं ते तुलनां कुर्वन्ति, तत्र सदृशः इति कथं वदन्ति, इव इति कथं वदन्ति इति अस्ति खलु. तत्र किमर्थम् इत्युक्ते मनोहरता. इदानीं तत्र दृष्ट्वा यथा मनः आकर्षितं भवति तथैव अत्र चन्द्रं दृष्ट्वा यथा वयम् आकर्षिताः भवामः तथैव अत्रापि तत्र मुखं दृष्ट्वा तथा अस्ति इति तत्र कविः वर्णयति. एवमेव उपमानवाचकः नाम तत्र तुलनां कर्तुं पदं वयम् उपयोगं कुर्मः, तद् इव अथवा यथा अथवा सदृशः इति वयं प्रयोगं कुर्मः. अग्रे गच्छामः, किमस्ति इति पश्यामः. तत्र अग्रिमम् अस्ति, तत्र अम्भोरुहमिवाताम्रं मुग्धे करतलं तव. तव करतलं, तव करतलं कथमस्ति इत्युक्ते अंभोरुहम् इव. अंभोरुहम् इत्युक्ते कमलं, तावरे अंतल हेळಬಹುದಲ್ವಾ, ಹಾಗಿದೆ इति सः कथयति. करतलं कथमस्ति, हे मुग्धे तव करतलं अंभोरुहम् इव आताम्रम्. आताम्रम् इत्युक्ते रक्तवर्णम् अस्ति, रक्तम् अस्ति इति सः कथयति. अतः अत्र किं किम् अस्ति इति भवन्तः वदन्तु. अहं वदामि उपमेयः कः, उपमानं किम्, एवमेव साधारणधर्मः कः, अपि च तत्र उपमानवाचकशब्दः कः इति भवन्तः आलोच्य वदन्तु. भवन्तः उपमानं किमस्ति, अंभोरुहः इति उपमानं. नाम अत्र वयं किं कुर्मः, तुलनां कुर्मः. ಇದು ಹೀಗಿದೆ ಅನ್ನೋ ರೀತಿಯಲ್ಲಿ ನಾವು ಹೇಳ್ತಾ ಇದ್ದೀವಿ, ಹಾಗಾಗಿ ಈ ರೀತಿ ಅಂತ ಬಳಸ್ತೀವಲ್ವಾ, ಆ ರೀತಿ ತುಲನೆ ಮಾಡುವಂಥದ್ದು ಉಪಮಾನಂ ಅಂಭೋರಃ. ಉಪಮೇಯಃ ಮುಗ್ಧಾಯಾಃ करतलं, मुग्धा इति संबोधनं तत्र. अतः मुग्धायाः करतलं, करतलं कथमस्ति, तत्र अंभोरुहः इति वदति. अग्रे किमस्ति, साधारणधर्मः कः, आं समीचीनं भुवनः, आम् आताम्रम्. आताम्रम् इत्युक्ते रक्तं,
रक्तमित्युक्ते पूर्णतया रक्तमिति नास्ति, यथा इदानीं कमलं पश्यामः तथा इत्यर्थः। तत्र तादृशं सौन्दर्यं वर्तते मुग्धायाः करतलम् इति अस्य अर्थः। एवं तर्हि साधारणधर्मः ज्ञातवन्तः, तर्हि उपमानवाचकशब्दः कः इति इदानीं चिद्रूपः कथयति। उपमानवाचकः इव इति शब्दः। समीचीनम् उक्तवन्तः। अग्रे गच्छामः। रूपकालङ्कारः अग्रिमम् अस्ति, रूपकालङ्कारः इति। अस्य लक्षणम् ईषद् उपमानालङ्कार इव भाति किन्तु तथा नास्ति। किमर्थमित्युक्ते पश्यन्तु, तत्र उपमेय उपमान उभयोः शब्दयोः अपि प्रयोगः अत्र अस्ति, किन्तु तत्र समानं किम् इत्युक्ते अभेदः। तत्र तु भेदः अस्ति, इव इति तत्र ತುಲನಾಂ ಕುರುವಂತೆ ತತ್ರ ಅಲ್ಲಿ ಈ ರೀತಿ ಅನ್ನೋ ರೀತಿಯಲ್ಲಿ ಅಲ್ಲಿ ಏನು ಮಾಡ್ತಿದ್ದಾರೆ ಅಂದರೆ ಹೋಲಿಸ್ತಾ ಇದ್ದಾರೆ. ಹೋಲಿಸೋದು ಉಪಮಾಲಂಕಾರ. ಇದು ಹೋಲಿಕೆ ಅಂತಲ್ಲ, ಸಹಜವಾಗಿ ಅದೇ, ಬೇರೆ ಅಲ್ಲ. ಹಾಗಾಗಿ ಇಲ್ಲಿ ಏನು ಹೇಳ್ತಿದ್ದಾರೆ ಅಂತ ಕೇಳಿದ್ರೆ, ಉಪಮಾನ ಉಪಮೇಯಯೋ ಅಭೇದ ಭೇದ ನಾಸ್ತಿ ಇತ್ಯರ್ಥ. ಏಕತ್ವಂ ಇತಿ ತಸ್ಯ ಅರ್ಥ. ಎಲ್ಲಿದೆಯೋ ಅದನ್ನು ರೂಪಕಾಲಂಕಾರ ಅಂತ ಹೇಳ್ತಾರೆ. उपमानम् इति एवं चिन्तयामः, उपमेयम् इति यदि चिन्तयामः, अनयोः भेदः नास्ति, समानम् एकमेव, तदेव रूपकालङ्कारः इति भवति. एकम् उदाहरणं पश्यन्तु, भवन्तः अवगच्छन्ति. पश्यन्तु, अत्र रूपकालङ्कारस्य उदाहरणमस्ति. अत्र मुखचन्द्रो विराजते इत्यस्ति. पुनः वदन्तु, मुखचन्द्रो विराजते. अत्र मुखचन्द्र, तत्र पदद्वयं, पदे स्तः, तत्र पदे मुख चन्द्र, अतः योजनं कृतं. मुख एव चन्द्रः इति मुखचन्द्रः इति भवति. तत्र पश्यन्तु, तत्र मुखमित्यपि अस्ति. तत्र चित्रं पश्यन्तु, मुखं चन्द्रः, उभौ तत्र स्तः, किन्तु उभयोः उत्तरं किमागतम् इत्युक्ते एका एव. तत्र इदानीम् एकस्यैव चित्रमस्ति, मुखस्य एकस्यैव मुखस्य चित्रमस्ति अत्र. अतः अत्र किं भवति इत्युक्ते, तत्र मुखम् एव चन्द्रः, अत्र भेदः नास्ति, तत्र अभेदः. अतः तत्र अभेदः यत्र वर्ण्यते तत्र रूपकालङ्कारः. अनयोः शब्दयोः, नाम अनयोः उपमान उपमेययोः योगेन तत्र उत्तरं किमागतम् इत्युक्ते एकम् इत्येव आगतम्. अतः मुखमेव चन्द्रः, मुखम् एव चन्द्रः इत्यस्ति. अतः मुखचन्द्रः विराजते इति कृतम्. अत्र रूपकालङ्कारः. द्वितीयम् उदाहरणं यदि पश्यामः चेत्, पश्यन्तु, तत्र विद्याधनं सर्वधनप्रधानं. भवन्तः जानन्ति विद्याधनं सर्वधनप्रधानं. पश्यामः, तत्र विद्या एव धनं, विद्याधनम् इति भवति. विद्या एव धनं, विद्या एव धनम् इत्यस्य अर्थः, तत्र भेदः नास्ति. धनमस्ति, अत्र धनमस्ति, तत्र विद्यायाः चित्रमस्ति. विद्या इत्युक्ते तत्र दर्शनार्थमेव तत्र स्थापितं. तथैव अत्र किमस्ति, अनयोः भेदः नास्ति, अभेदः. अतः अभेदः यत्र भवति, एकत्वं यत्र भवति, तत्र रूपकालङ्कारः. अत्र किमस्ति तर्हि, उपमान उपमेययोः तत्र किमस्ति, भेदः नास्ति. अतः अत्र रूपकालङ्कारः. विद्या एव धनं, विद्याधनम्. अतः विद्या एव धनम् इति वर्णनेन उपमेय उपमानयोः विद्याधनयोः शब्दयोः अभेदः वर्णितः. अतः किं वदामः, अस्य विद्याधनम् इति रूपकालङ्कारः. अग्रे गच्छामः. तत्र पुनर्मननाय एकवारं स्मरणं कुर्मः, किं किमस्ति इति. भवन्तः स्वयम् इदानीं चिन्तयन्तु, रूपकालङ्कारो वा उपमालङ्कारो वा इति भवन्तः चिन्तयन्तु. विद्वान् तव वाणी सुधेव मधुरम् इत्यस्ति. तत्र सुधा इव मधुरं, सुधेव मधुरम् इति पदच्छेदः, सुधा इव मधुरम् इति भवति. आलोचयन्तु, भवन्तः आलोच्य वदन्तु. एवमेव अग्रे अस्ति, तत्र श्रीरामः समुद्रः इव गम्भीरः. ಗಂಭೀರಃ ಇತ್ಯುಕ್ತೆ ಆಳ ಎಷ್ಟು ಅಂತ ಗೊತ್ತಾಗಲ್ಲ, ಗಂಭೀರವಾಗಿದೆ ಅಂತ ಹೇಳ್ತೀವಿ. ಗಂಭೀರ ಅಂತ ಹೇಳಿದ್ರೆ ಅವರ ಆಳ ಏನು ಅನ್ನೋದು ಗೊತ್ತಾಗಲ್ವಲ್ಲ. ಸಮುದ್ರದಂತೆ ಗಂಭೀರ ಅಂದರೆ ಅವನ ಒಳಗಿರುವಂಥ ಶಕ್ತಿ ಎಷ್ಟು ಅನ್ನೋದು ಗೊತ್ತಾಗಲ್ಲ. ಹಾಗಾಗಿ ಅದಕ್ಕೆ ಗಂಭೀರ ಇತಿ ವದಾಮಃ. ತಸ್ಯ ಗಂಭೀರ ಇತಿ. ಶ್ರೀರಾಮः समुद्र एव गम्भीरः. भवन्तः आलोचयन्तु, अत्र कः नाम अलङ्कारः आगतः इति पश्यन्तु. एवमेव तत्र नाम उपमालङ्कारो वा रूपकालङ्कारो वा इति भवन्तः आलोच्य भवन्तः अग्रे गच्छामि. एवमेव सौजन्यमेव सुवर्णम् इति.
सौजन्यमेव सुवर्णम्। उपमालङ्कारः ज्ञातवन्तः, एवमेव रूपकालङ्कारोपि भवन्तः ज्ञातवन्तः। तर्हि अत्र पश्यन्तु किं स्यात् इति भवन्तः पश्यन्तु अग्रे। तत्र पदारविन्दं। तर्हि इमानि वाक्यानि भवन्तः दृष्ट्वा भवन्तः स्वयं स्वयं कुर्वन्तु। किम् आगच्छति इति अग्रे गच्छामि। तर्हि अभ्यासः अस्ति, गृहकार्यं। गृहकार्यमस्ति, भवन्तः पश्यन्तु, अलङ्कारं विवृणत। तत्र कः अलङ्कारः इति भवन्तः वदन्तु। मुखं कमलमिव, एवं चरणारविन्दं, ज्ञानामृतं पीत्वा तुष्टः, एवमेव रिक्तस्थानं पूरयत। अलङ्काराः डैश् वर्धकाः। भवन्तः आलोच्य लिखन्तु, रिक्तस्थानं पूरयत। एकस्य व्यञ्जनस्य डैश् नाम रिक्तस्थाने किं भवति इति भवन्तः आलोचयन्तु। एकस्यैव व्यञ्जनस्य अनुप्रासः। तर्हि मध्ये किं पदं तत्र योजनीयम् इति भवन्तः आलोचयन्तु। इदानीम् अभ्यासे नाम गृहकार्ये तृतीयः प्रश्नः अस्ति, वर्ण्यं वस्तु किं? तत्र भवन्तः रिक्तस्थाने पूरयन्तु। भवन्तः एकवारं पुनः मननं कुर्वन्तु, स्वयं मननं कृत्वा वदन्तु। तत्र सादृश्यं वर्ण्यते, तत् किम् इति भवन्तः कुर्वन्तु, लिखन्तु तत्र। एवमेव उपमान उपमेययोः तत्र किं रूपकं, तत्रापि भवन्तः आलोच्य उत्तरं वदन्तु। अत्र अभ्यासकार्यं समाप्तं। यदि प्रश्नाः सन्ति भवन्तः पृच्छन्तु। यदि प्रश्नाः सन्ति, अहमपि उत्सुकः अस्मि, ईषद् उत्सुकः अस्मि। यदि भवन्तः प्रष्टुम् उत्सुकाः सन्ति, अहञ्च उत्तरं वक्तुम् अहमपि ईषत् प्रयत्नं करिष्यामि। पश्यामः। छात्राः इत्युक्ते प्रश्नाः एव तत्र। गुरुः इत्युक्ते कः इत्युक्ते तत्र उत्तरं भवेत्। अतः अहम् ईषत् प्रयत्नम् अहमपि करोमि। ममापि एकः अवकाशः भवतु, भवन्तः पृच्छन्तु, अहम् इदानीम् उत्तरं वक्तुं प्रयत्नं करोमि। कः प्रश्नः महती भवत्याः प्रश्नः कः? समीचीनः प्रश्नः, उत्तमः प्रश्नः। सा पृच्छति, अलङ्कारस्य प्रयोजनं किं? किमर्थं वयं जानीमः अलङ्कारस्य प्रयोजनं किं? समीचीनम्, उत्तमः प्रश्नः। तत्र अलङ्कारस्य विषये भवन्तः जानन्ति, सौन्दर्यं विना न किमपि तत्र शोभावर्धकाः न भवन्ति। सौन्दर्यमेव प्रधानं भवन्ति। वयं किमर्थम् अलङ्कारं कुर्मः प्रतिदिनम् इत्युक्ते तत्र सर्वे मां पश्येयुः, तथा मनसि आगच्छति, सहजतया आगच्छति। इदानीं देवमन्दिरं गच्छामः, मन्दिरं गत्वा देवं पश्यामः, तत्र अलङ्कारं नास्ति चेत् तथा एवम् अस्तु इति वदामः। यदि तत्र बहु समीचीनतया अलङ्कारं कृतवन्तश्चेत्, अद्य किं भोः, देवः साक्षात् अस्ति एव इति यथा वदामः, तत्र अलङ्कारः एव ईषत् तत्र कारणं भवति। अतः अलङ्कारस्य प्रयोजनं किम् इति पूर्वमेव एकवारम् उक्तवान्, पुनः स्मरणाय कथयामि। तत्र वर्धकाः भवन्ति, शोभावर्धकाः भवन्ति, सौन्दर्यवर्धकाः भवन्ति अलङ्काराः। समीचीनः प्रश्नः। भवानपि भवितुम् अर्हति भोः, भवानपि कविः एव, तथा चिन्ता मास्तु, भवानपि कविः भवितुम् अर्हति। यतः वयं सर्वे कवयः भवामः, किन्तु तत्र साधनम् अपेक्षते। न केवलं साधनम्, अपि च शोधनं, तदनन्तरं बोधनम्। अतः वयमपि कविः भवामः, किन्तु तत्र साधनं कुर्मः, शोधनं कुर्मः, अनन्तरमेव तत्र कार्ये आगच्छामः। तावत्पर्यन्तं कार्यप्रवेशः न भवति, न शोभनं भवति इति। समीचीनः प्रश्नः। इतोपि प्रश्नाः सन्ति वा? समीचीनं। सर्वेभ्यः धन्यवादः। भवन्तः सम्यक्तया अधीयमानाः सन्ति इति अहं भावयामि। पुनः मिलामि। धन्यवादः। काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः, सज्जनाः सन्तु निर्भयाः। धन्यवादः सर्वेभ्यः।